हम लोगों के जो हमारी जो आचार्य परंपरा है, उसी आचार्य परंपरा के अन्यतम आचार्य, ज्योतिष के प्रकांड विद्वान और अंतर्राष्ट्रीय ख्याति प्राप्त पंडित कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालय के पूर्व कुलपति और हमारी गुरु परंपरा में आने वाले और वर्तमान में केंद्रीय संस्कृत विश्वविद्यालय लखनऊ परिसर के निदेशक माननीय सर्वनारायण झा जी से मैं निवेदन करता हूं, वो अपने उद्बोधन से हम लोगों को कृतार्थ करें। कृपया समय पर इसको समाप्त करने की, इस सत्र को समाप्त करने की हमारी सहायता करेंगे माननीय गुरुदेव झा जी। इसमें मेरा भगवती जी इसमें है क्या, वो मेरा पीपीटी है इसमें संयोजक फिगर है वो दिया हुआ पहले से। या श्री स्वयं सुकृतिनां भवनेश्वलक्ष्मी पापात्मनां कृतधियां हृदये सुबुद्धिः श्रद्धा सतां कुरुजनप्रभवस्य लज्जा तां त्वां नतास्मि परिपालय देवी विश्वम्। केंद्रीय विश्वविद्यालयस्य संस्कृतस्य अस्माकं प्राक्तन राष्ट्रीय संस्कृत संस्थानस्य परिसरेषु राष्ट्रीय शिक्षा नीतेः क्रियान्वयनम् अस्मादिव सत्रात् क्रियते। अस्माकं पुरतः सौभाग्यात् विराजमानाः वर्तन्ते अनेकेषां विश्वविद्यालयानां कुलपतयः। अस्माकं कुलपतयः अस्माकं यत् चिन्तनं वर्तते राष्ट्रीय शिक्षा नीति दृष्ट्या, तस्मिन् विषये अत्यन्तेन संक्षेपेण अहं किमपि वदामि। अस्मदीया परंपरा आसीत् उत्कृष्टतमः कश्चित् वैयाकरणः। तस्मिन् सन्दर्भे अस्माभिः कथ्यते यथा वैयाकरणः वर्तते तथैव नैयायिकोऽपि वर्तते। व्याकरणं सम्यक् जानाति, परिष्कारं सम्यक् दृष्ट्या जानाति। कश्चित् साहित्यस्य उत्कृष्टः विद्वान् वर्तते, तर्हि ते साहित्यिकाः महान्तः सन्ति। कथं साहित्यं जानन्ति, वैयाकरणाः अपि सन्ति, दार्शनिकाः अपि सन्ति। अर्थात इंटरडिसिप्लिनरी, मल्टीडिसिप्लिनरी अस्माकं संस्कारः आसीत्। राष्ट्रीय शिक्षा नीतौ मल्टीडिसिप्लिनरी इंटरडिसिप्लिनरी व्यक्तित्वम् आगच्छतु इत्यत्र तैः महान् आयासः विहितः। अस्माकं प्राक्कालात् एषः संस्कारः आसीत्। पुनः वयं तत्र गच्छामः। यदि अस्माकं कृते संस्कृत विश्वविद्यालयस्य विदुषां कृते तथा कश्चन नूतनः आयासः नास्ति, नूतनस्य आयासस्य विषयः नास्ति। केवलम् औपचारिकतया अस्माभिः किम् आचरणीयं तद् अस्माकं कुलपतिमहोदयेः चिन्तनं कृतं। तदेव चिन्तनम् इदानीं वयं कार्यान्वयनं कर्तुम् अग्रे गच्छामः। तत्र एकवारम् अग्रे सारयतु। नेक्स्ट अत्र
राष्ट्रीयशिक्षानीतिमनुसृत्य यथा तैः सङ्कल्पना कृता वर्तते चत्वारः पाठ्यक्रमाः भवेयुः। प्राक्कालात् अस्माकं परम्परा आसीत्। तत्र भवन्तः पश्यन्ति कि चतुर्वर्षीयस्नातकप्रतिष्ठापाठ्यक्रमः चतुर्थवर्षं पूर्णतः शोधकार्यस्य कृते समर्पितं वर्तते। 4 years ऑनर्स कोर्स अस्माभिः या संकल्पना वर्तते कुलपतिमहोदयानां यदस्माकं चिन्तनं वर्तते तद्दृष्ट्या अस्माकं विश्वविद्यालये अहं तु चिन्तयामि अत्र संस्कृतविश्वविद्यालयस्य नैके कुलपतयः सन्ति। केन्द्रीयसंस्कृतविश्वविद्यालयानां कुलपतयः सन्ति एव, राज्यसर्वकारस्यापि विश्वविद्यालयानां संस्कृतविश्वविद्यालयानां कुलपतयः सन्ति। ते राष्ट्रीयशिक्षानीतिमनुसृत्य अग्रे गन्तुं शक्नुवन्ति। अत्र चतुर्वर्षीयस्नातकप्रतिष्ठापाठ्यक्रमः 4 years ऑनर्स कोर्स अस्ति। द्वितीयः पाठ्यक्रमः अस्माकं वर्तते यः 4 years ऑनर्स कोर्स कृतवान् स्यात् तस्य कृते 1 year स्नातक पीजी कोर्स अस्ति। एकवर्षीयस्नातकोत्तर पाठ्यक्रमः केवलं चतुर्वर्षीयस्नातकप्रतिष्ठापाठ्यक्रमोत्तीर्णछात्राणां कृते वर्तते। अन्यः पञ्चवर्षीय संश्लिष्ट स्नातकोत्तर पाठ्यक्रमः 5 years इंटीग्रेटेड शास्त्रीय आचार्य कोर्स इति तृतीयः पाठ्यक्रमः। चतुर्थः यः त्रिवर्षीयः स्नातक पाठ्यक्रमः कृतवान् अस्ति तस्य कृते द्विवर्षीय स्नातकोत्तर पाठ्यक्रमः द्वितीयवर्षं पूर्णतः शोधकार्यस्य कृते समर्पितम्। अयं पाठ्यक्रमः त्रिवर्षीय स्नातक पाठ्यक्रमोत्तीर्ण छात्राणां कृते वर्तते। एते चत्वारः पाठ्यक्रमाः अस्माभिः चालिष्यन्ते इति अस्माकं कुलपतिमहोदयानां सङ्कल्पः वर्तते। द्वितीयः विषयः, इतः पूर्वम् अस्माकं समस्या भवति स्म ड्राप् औट् रेट् कथं भवेत्, शून्यमेव स्यात्। कश्चित् छात्रः शास्त्रीकक्षायां प्रवेशम् इच्छति, प्रविश्य शास्त्रीकक्षाम् उत्तीर्य येन केनापि कारणेन सः पठितुं नार्हति, बहिः गन्तुम् इच्छति। तस्य कृते सः यः कालः एकवर्षस्य तस्य किमपि फलं न भवति स्म। इदानीम् अस्माकं प्रावधानानुसारेण अस्माभिः यत् प्रावधानं विहितं तर्हि शास्त्रीकक्षा प्रथमवर्षम् अधीत्यपि सः बहिः गन्तुम् इच्छति, गच्छतु। तदर्थमपि अस्माभिः शास्त्रीप्रमाणपत्रं दास्यते। तत्र सर्टिफिकेट् एकवर्षस्य कृते अध्ययनस्य कृते शास्त्री सर्टिफिकेट् अस्माभिः दातुं शक्यते। यदि कश्चित् द्वितीयवर्षं पठित्वा तत्र राष्ट्रीयशिक्षानीतौ मल्टी एक्सीट् मल्टी एंट्री इति प्रावधानमस्ति, तद्दृष्ट्या शास्त्री प्रथमवर्षम् अधीत्य गन्तुमर्हति चेत् गच्छतु, द्वितीयवर्षम् अधीत्य गन्तुमर्हति चेत् तदानीमपि डिप्लोमा शास्त्री डिप्लोमा दत्वा अस्माभिः तत्र तेषां कृते सौविध्यं कर्तुं शक्यते। शास्त्री तृतीयवर्षे अधीत्य यदि गन्तुम् अर्हति तर्हि तस्य कृते शास्त्री उपाधिः अस्माभिः दास्यते। यश्च चतुर्थवर्षं यावत् कण्टिन्यू करोति तस्य कृते शास्त्री प्रतिष्ठा इति अस्माभिः दास्यते। यः शास्त्री प्रतिष्ठाम् उत्तीर्य ततः अनन्तरमपि अध्ययनं कर्तुम् इच्छति तदर्थं तु अस्माकं कृते अस्त्येव एकवर्षीयः आचार्यपाठ्यक्रमः। तत्र अग्रिमं प्रदर्शयतु। यथा इतः पूर्वम् अस्माभिः प्रतिपादितं कि डिसिप्लिनरी प्रावधानम् अस्माभिः विहितं वर्तते। तत्र अयम् अस्माकं पाठ्यक्रमे यः कश्चित् शास्त्रीकक्षायां प्रवेशं स्वीकरोति, शास्त्रीकक्षायाम् एककालावच्छेदेन शास्त्रद्वयं पठितुम् अर्हति। यः कश्चित् साहित्यस्य छात्रः साहित्यं पठितुमर्हति, व्याकरणमपि पठितुमर्हति, इच्छति चेत् व्याकरणं विहाय साहित्यं पठितुमर्हति, ज्योतिषमपि पठितुमर्हति। अर्थात शास्त्री तृतीयवर्षस्य परीक्षां दत्वा तेषां पार्श्वे 2 विकल्पो भवेताम्। एकः विकल्पः यदि शास्त्री साहित्यस्य अस्ति तर्हि साहित्याचार्यं कर्तुमर्हति। द्वितीयोपि विकल्पः यदि किमपि अन्यं शास्त्रं किमपि स्वीकृत्य अधीतवान् अस्ति तर्हि एकैव छात्रः एककालावच्छेदेन साहित्यस्यापि विद्वान् भवितुमर्हति, व्याकरणस्यापि विद्वान् भवितुमर्हति। किञ्च आचार्यकक्षायां प्रवेशं शास्त्रीमुत्तीर्य व्याकरणाचार्येपि प्रवेशं कर्तुं समर्थः भवितुमर्हति। एतादृशं प्रावधानम् अस्माभिः कृतं वर्तते। तत्र डिसिप्लिन् स्पेसिफिक् कोर्स् यदस्माभिः कृतं वर्तते तत्, किञ्च डिसिप्लिन् स्पेसिफिक् एलेक्टिव् अस्ति, तृतीयं पत्रं वर्तते जेनेरिक् एलेक्टिव्। त्रिषु आहत्य यदि ते इच्छन्ति, कश्चित् तथा छात्रः यः
व्याकरणम् अधीत्य न्यायाचार्यं कर्तुम् अर्हति इच्छति, शास्त्रीकक्षायां व्याकरणम् अधीतवान् आचार्यकक्षायां न्यायं पठितुम् इच्छति, तथापि प्रावधानम् अस्माभिः कृतं वर्तते। न्यायशास्त्रस्य कश्चित् छात्रः शास्त्रीकक्षाम् उत्तीर्य व्याकरणस्य आचार्यं कर्तुम् इच्छति, तर्हि तथापि प्रावधानम् अस्माभिः कृतं वर्तते। एतदेव केवलं नास्ति, यदि कश्चित् छात्रः व्याकरणशास्त्रीकक्षाम् उत्तीर्य MCA कर्तुम् इच्छति, कंप्यूटर एप्लिकेशन मास्टर कर्तुम् इच्छति, तर्हि तदर्थमपि प्रावधानम् अत्र वर्तते कि VA मध्ये तत्र डिसिप्लिन् स्पेसिफिक् तु तथैव स्यात्, जेनरिक्, किञ्च AECC मध्ये AEEC मध्ये यदि 24 क्रेडिट्स् अर्जनं करोति तदानीं शास्त्रीकक्षाम् उत्तीर्य सद्यः MCA कर्तुम् अर्हः स्यात्, तदानीं तथापि प्रावधानं वर्तते। यदि कश्चित् छात्रः शास्त्रीम् उत्तीर्य हिंदी MA कर्तुम् इच्छति, तथापि प्रावधानं वर्तते। यदि कश्चित् छात्रः शास्त्रीम् उत्तीर्य अर्थशास्त्रे MA कर्तुम् इच्छति, तथापि प्रावधानमस्ति। अपि च शास्त्री प्रथम वर्षम् अधीत्य कदाचित् दुर्भाग्यात् बहिः गच्छति, तर्हि तेषां कृते चिन्ता नास्ति। कथं चिन्ता नास्ति? एबिलिटी इन्हान्स्मेंट कोर्स मध्ये, स्किल इन्हान्स्मेंट कोर्स मध्ये अस्माभिः तथा प्रावधानं विहितम्। इदानीं राजपूत महोदयैः उक्तं, तस्मिन् सन्दर्भे द्वित्रीणि वाक्यानि वदामि। प्रतिवर्षं शास्त्री प्रथम वर्षे, शास्त्री द्वितीय वर्षे, आचार्य शास्त्री तृतीय वर्षे च प्रतिवर्षम् अस्माकं कृते, अस्मत् छात्राणां कृते तत्र विकल्पः वर्तते। विकल्पः कः? एकस्मिन् पत्रे स कर्मकाण्डं पठितुम् अर्हति। ऑफिशियली तत्र परीक्षा भविष्यति, कर्मकाण्डं पठितुम् अर्हति। कर्मकाण्डं निच्छति चेत् कंप्यूटर साइंस मध्ये प्रोग्रामिंग पठितुम् अर्हति, वेब डिजाइनिंग पठितुम् अर्हति। किंच अस्माकं परिसराः तु विभिन्नेषु क्षेत्रेषु सन्ति, तो यस्मिन् क्षेत्रे ये परिसराः सन्ति तस्मिन् स्थाने स्थानीयं यत् किमपि तथा एक्टिविटी अस्ति तस्यापि अध्ययनं सः कर्तुम् अर्हति इति प्रावधानम् अस्माभिः विहितं वर्तते। किंच इदानीं विवेकस्य चर्चा जाता। कश्चित् ज्योतिषस्य आचार्यः भवति, आचार्यं कृत्वा स उपनिषत् न जानाति, उपनिषत् किमस्ति न जानाति, गीता न जानाति, यतोहि पाठ्यक्रमे नास्ति। अत्र तथापि प्रावधानमस्ति तर्हि सर्वेपि छात्राः निश्चितरूपेण उपनिषदः केचन तत्र कांश्चन अंशाः पठेयुः, गीतायाः केचन भागाः तत्र तेपि पठेयुः, तत् विवेकदृष्ट्या संस्कारदृष्ट्या। किंच अस्माकं छात्राः शास्त्रीकक्षाम् उत्तीर्य आचार्यकक्षां च उत्तीर्य यदा बहिः गच्छन्ति, एकं पदम् अद्यत्वे पूर्वमपि आसीत् कि छात्राः अस्माकं रिलीजियस् टीचर् रूपेण कार्यं कर्तुम् इच्छन्ति। समापयामः वा? अस्तु, तथापि प्रावधानम् अस्माभिः कृतं वर्तते। यत्र शास्त्रीकक्षायां 3 वर्षेषु स्किल डेवलपमेंट कृते, वैल्यू बेस्ड एजुकेशन, एबिलिटी इन्हांसमेंट तत् कथं भवितुमर्हति? एकैकस्मिन् वर्षे सत्रान्ते छात्राणाम् इंटर्नशिप अस्माभिः निर्धारितम्। इंटर्नशिप द्वारा कुत्र अस्माकं छात्राः इंटर्नशिप कर्तुं गच्छेयुः? ये केचन कंप्यूटर साइंस पठितवन्तः सन्ति एबिलिटी इन्हांसमेंट मध्ये, स्किल डेवलपमेंट मध्ये, ते कंप्यूटर साइंस इंडस्ट्रीज मध्ये गत्वा इंटर्नशिप कर्तुम् अर्हाः स्युः। ये च कर्मकाण्डादिकं पठितवन्तः ते ट्रस्ट संचालित मंदिरेषु, किंच आर्मी, एयरफोर्स, नेवी इत्यादीनां यत्र यत्र मंदिराणि सन्ति तादृशी संस्था वर्तते, तासु संस्थासु तेषाम् इंटर्नशिप भवतु, येन ते ये जनाः अधिकारिणः विभागाः अस्माकं विश्वविद्यालयेन सह परिचिताः स्युः, अस्माकं छात्रैः सह परिचिताः स्युः। यदा अस्माकं छात्रः तत्र JCO RT कृते गच्छति तदानीं तस्य प्रयोजनमेव न भवेत्,
यत् कुतः आगतः, किम् अधीत्य आगतः, एतत् सर्वमपि प्रावधानं तत्र अस्माकं कुलपतिमहोदयानां स्वीकृत्य तेषां चिन्तनेन अस्माभिः विहितं वर्तते कि छात्राः, एकः छात्रः यदा आचार्यः भविष्यति स स्वकीयं शास्त्रं तु जानात्येव, एकम् अन्यदपि शास्त्रं जानाति, सङ्गणकं जानाति, कर्मकाण्डं जानाति। तत्र एबिलिटी एन्हान्स्मेण्ट् मध्ये, स्किल् डेवलप्मेण्ट् मध्ये च प्रवचनादिकं कथं कर्तव्यं तदर्थमपि प्रावधानम् अस्माभिः कृतं वर्तते। इंटर्नशिप कृतेपि ते छात्राः ये एबिलिटी एन्हान्स्मेण्ट् मध्ये कथा प्रवचनादिकं कर्तुम् आप्शन् दत्तवन्तः सन्ति, ते ये अस्माकं महान्तः सन्त किंवा समाज उद्धारकाः, किञ्च अन्ये ते ये तादृशाः रिलीजियस् गुरवः सन्ति, तेषां पार्श्वे ते तत्र गत्वा 42 डेज इंटर्नशिप कृत्वा आगन्तुं शक्नुवन्ति। तथा अस्माकं या परंपरा आसीत्, यः कश्चित् पंडितः भवति स्म, स्वकीयं शास्त्रं जानाति स्म, शास्त्रेण सह अन्यानि शास्त्राणि कानिचित् जानन्ति स्म, किञ्च कर्मकाण्डादिकमपि जानन्ति स्म। तेन सह अद्यत्वे अस्माकं कुलपतिमहोदयानाम् आग्रहोऽपि आसीत् कि युगानुगुणं पाठनीयं, शास्त्राणि पाठनीयानि। शास्त्रं तु अत्यावश्यकं वर्तते, किन्तु अहम् एकं वाक्यं स्मरामि इदानीं, कुलपतिमहोदयानां वाक्यं कि साइंस टेक्नोलॉजी वाहनम् अधिरूह्य अस्माकं शास्त्राणि, दर्शनानि, वेदांगानि संपूर्णे जगति विलसन्तु इति तेषां श्रीमतां श्रीनिवास वरखेड़ी महोदयानां संकल्पः। अस्मदीयाः छात्राः न केवलं संस्कृतस्य विद्वांसः भवेयुः, तेषां यत्किमपि प्रयोजनम् इदमपि प्रावधानम् अत्र कृतं वर्तते। यः कश्चित् शास्त्रीकक्षाम् उत्तीर्य एम.ए. इंग्लिश कर्तुम् इच्छति, सः शास्त्रीकक्षाम् उत्तीर्य एम.ए. इंग्लिश अपि कर्तुम् अर्हति। तथा प्रावधानम् अत्र कृतं वर्तते। तदर्थं क्रेडिट् इत्यस्य यत्किमपि प्रावधानम् अस्माभिः कर्तव्यमासीत् तत्सर्वमपि अस्माभिः कृतं वर्तते। एतादृशं यत् चिन्तनम् अग्रे सारयन्तु। तत्र दक्षता संवर्धनोपायाः अस्माभिः कथं करणीयः, तदृष्ट्या भाषादृष्ट्या संस्कृतम् अनिवार्यरूपेण अस्माभिः पाठ्यत एव, हिंदी पाठ्यत एव, आङ्ग्लमपि पाठ्यत एव। इतोपि विषयदृष्ट्या सङ्गणकविज्ञानस्य, संस्कृतानुवादस्य, पाण्डुलिपिसम्पादनस्य इतोपि वैशिष्ट्यं अस्यां सभायां श्रीमतां तत्र भवतां पूर्वनिदेशकवर्याणाम् आचार्याणां कमलाकान्त मिश्र महोदयानां स्वागतम् अभिनन्दनं च वयं कुर्मः विश्वविद्यालयपक्षतः। इतोपि एकः विशिष्टः विषयः वर्तते। अयमपि विषयः अस्माकं कुलपतिमहोदयस्य चिन्तनं वर्तते। अन्तिमयां पश्यन्तु भवन्तः, अपठितस्य विषयस्य स्वीयेन पठित्वा विषयज्ञानसंवर्धनोपायाः। एकस्मिन् दिने तैः चर्चायाः क्रमे उक्तवन्तः कि अस्माभिः तथा किमपि प्रावधानं कर्तव्यं यत्र यद् विषयं छात्रं न पाठितवान् तदपि विषयं छात्रः स्वीयेन शक्त्या पठित्वा तस्य अध्ययनं कर्तुं शक्नुयात्। अर्थात् यं विषय, ये केचन ग्रन्थाः, ये केचन सिद्धान्ताः, तान् सर्वान् सिद्धान्तान् पाठयितुं कालः न भवति अध्यापकानां। एकस्य ग्रन्थस्य अध्यापनं कृतं, तदनु ये अवशिष्टाः ग्रन्थाः, अवशिष्टाः सिद्धान्ताः, तेषां सिद्धान्तानां स्वीयेनैव अध्ययनं कृत्वा ते दक्षाः कथं भवेयुः इति या प्रवृत्तिः, इति या शक्तिः, तस्याः अपि संवर्धनं भवतु। तदृष्ट्या एषा या पङ्क्तिः, अपठितस्य विषयस्य स्वीयेन पठित्वा विषयज्ञानसंवर्धनोपायाः अस्माभिः कल्पनीयाः। तदर्थं श्रीमद्भिः उक्तं यद् यस्य पाठनं वयं कुर्मः तस्य परीक्षां न कृत्वा यस्य पाठनं न कृतवान् तस्य अध्यायस्य तत्र परीक्षां करोतु कि स कथं तेषां मेधा अस्ति, कथं सः परीक्षां लिखितुम् अर्हः भवति। तादृशमपि अस्माभिः प्रावधानम् अत्र कृतं वर्तते। इतोपि अग्रे कौशलदृष्ट्या अस्माकं छात्राः शास्त्रीकक्षां वा आचार्यकक्षां वा उत्तीर्य यदा बहिः गच्छन्ति तदा कदाचित् एवं भवति
संस्कृतं जानाति संस्कृतस्यैव केवलम् अवसरः भवति चेत् सः कार्यं कर्तुम् अर्हति, अन्यथा सः तु किमपि कर्तुं न अर्हः। तथा अस्माभिः न चिन्तनीयं यथा आङ्ग्लभाषां पठित्वा तत्र हिन्दीभाषां पठति वा कश्चित्, आङ्ग्लभाषां पठति वा कश्चित्, अर्थशास्त्रं वा पठति कश्चित्, तर्हि तदर्थं ते कथम् उपयुक्ताः भवन्ति, कथम् अर्हाः भवन्ति अन्येषु कर्मसु। अत्र कौशलदृष्ट्या वेब् पेज् निर्माणं, प्रोग्रामिङ्ग्, अकौण्टिङ्ग्, पौरोहित्यं, प्रशिक्षुता सेवा इत्यादिकं सर्वमपि सः कर्तुम् अर्हति इति दृष्ट्या तत्र अस्माभिः चिन्तनं कृतं वर्तते तत्र राष्ट्रीयशिक्षानीतिः। तदनु नैतिकमूल्याधारितशिक्षादृष्ट्या अपि अस्माभिः दक्षतासंवर्धनोपायाः कृताः। यतोहि सर्वेषामपि छात्राणां कृते अत्यावश्यकं भवति यत्र गीतायाः अपि अध्ययनं भवतु, उपनिषदः अध्ययनं भवतु, तद्दृष्ट्या अपि तत्र प्रावधानं कृतं वर्तते। सर्वेषां कृते अवसरः अस्ति। अग्रिमं इंटर्नशिप् अप्रेण्टिस्शिप्, इंटर्नशिप् अप्रेण्टिस्शिप्, यतोहि अस्माकं ये छात्राः भवन्ति, ये शास्त्रीकक्षायाम् आयान्ति तथा प्रभृति तेषां बुद्धौ किमपि न भवति। यदा आचार्यकक्षाम् उत्तीर्य PhD कृत्वा बहिः गच्छति तदानीं चिन्त्यति सेवा कुत्र भवेत्, सर्विस् कुत्र अस्माभिः करिष्यते, कथं करिष्यते। तदर्थं शास्त्री प्रथमवर्षतः आरभ्य एव इंटर्नशिप् भवेत्। यदि शास्त्री प्रथमवर्षे एव तेषां बुद्धौ अयं विषयः समागच्छेत् इतः अनन्तरम् अस्माभिः किं कर्तुं शक्यते। इदानीम् इंटर्नशिप् मध्ये वयं गन्तुं समर्थाः न भवामः तर्हि अन्तिमे समये वृत्तिं कथं प्राप्तुं शक्नुमः इति दृष्ट्या चिन्तनं शास्त्री प्रथमवर्षे एव छात्रेषु आगच्छेत्। तद्दृष्ट्या अयं विषयः अस्माभिः स्थापितः इंटर्नशिप् सर्वासु कक्षासु, शास्त्री फर्स्ट इयर, शास्त्री सेकेंड इयर, शास्त्री थर्ड इयर, आचार्य फर्स्ट इयर, सर्वत्र इंटर्नशिप् अस्ति। छात्रस्य या प्रकृतिः तां प्रकृतिम् अनुसृत्य कश्चित् प्रवचनं कर्तुम् इंटर्नशिप् कुर्यात्, कश्चित् कंप्यूटर साइंस इंडस्ट्रीज मध्ये इंटर्नशिप् कुर्यात्, कश्चित् अस्माकं विश्वविद्यालये अध्यापनं कर्तुम् इंटर्नशिप् कुर्यात्। यदि चेत् कुत्रापि न भवति इंटर्नशिप् तर्हि अस्माकं विश्वविद्यालयः एव इंटर्नशिप् कृते तस्य छात्रस्य अवसरं दास्यति तस्य छात्रस्य कृते। तथा प्रावधानम् अस्माभिः कृतं वर्तते। अपि च शास्त्रार्थस्य परम्परा क्षीयमाना दृश्यते। तद्दृष्ट्या तत्र एक्स्ट्रा करिकुलर् एक्टिविटी मध्ये शास्त्रार्थः, नाटकं, प्रश्नमञ्चः, NSS, NCC इत्येतेषां सर्वेषामपि प्रावधानं विहितं। सर्वेषां कृते तत्र अङ्काः अस्माभिः निर्धारिताः। यतोहि एवमेव एक्स्ट्रा करिकुलर् मध्ये कश्चित् नागन्तुम् इच्छति, अङ्काः दीयन्ते चेत् तेषां प्रवृत्तिः भवति। कश्चित् शास्त्रार्थी भवेत्, कश्चित् अभिनेता भवेत्, कश्चित् क्विज मध्ये आगत्य जनरल कॉम्पिटिशन इत्यादिषु गन्तुं शक्नुयात्। एवं दृष्ट्या अस्माभिः कृतम्। इतोपि अधिकः आवश्यकः आसीत्। तत्रापि अस्माकं कुलपति महोदयानां, श्रीनिवास बर्खेडी महोदयानां चिन्तनं वर्तते। मूल्याङ्कनं यद् भवतु, परीक्षा मूल्याङ्कनं सर्वतोभावेन आवश्यकं भवति। मूल्याङ्कनं यद् भवति तत् कथं, तत्र मूल्याङ्कने त्रयः बिन्दवः तेषाम् आशयः अस्ति। त्रयाणां बिन्दूनां तेषाम् आग्रहः अस्ति। ट्रान्स्पेरेन्सी भवतु, रिस्पोन्सिव् भवतु, ऑब्जेक्टिव् भवतु। रिस्पोन्सिव् भवतु, ऑब्जेक्टिव् भवतु, ट्रान्स्पेरेन्सी भवतु। तत्र तद्दृष्ट्या 40% मार्क्स् अध्यापकस्य हस्ते वर्तते। 40%। 40% मार्क् अस्माकं हस्ते अस्ति, अध्यापकानां हस्ते। 60% सेमेस्टर् एंड एग्जामिनेशन भविष्यति। तत् 40% मार्क्स् कथं एक्स्ट्रा करिकुलर् एक्टिविटी यदस्ति तदस्ति। इतोपि इतः पूर्वं क्रेडिट सिस्टम् अस्माभिः स्वीकृतं, चॉइस बेस्ड क्रेडिट सिस्टम् अस्माभिः स्वीकृतं। तद्दृष्ट्या एकस्य क्रेडिट इत्यस्य अध्यापनं यदा जातं तदनु सद्यः एव अध्यापकः मौखिकी परीक्षा यथा प्राक्काले भवति स्म, गुरुवः परीक्षां स्वीकुर्वन्ति स्म, वदतु शास्त्राणि वदन्तु, छात्राः वदन्ति स्म, तदर्थम् अङ्कान् वयं दद्मः। सा व्यवस्था पुनः अस्माभिः आनीता कि एकैकस्य क्रेडिट इत्यस्य अन्तिमे समये मौखिकी परीक्षा भविष्यति। सा च मौखिकी परीक्षा कथं भविष्यति, तथा न भविष्यति यथा अस्माभिः अद्यत्वे क्रियते।
तदर्थम् एकं सॉफ्ट्वेयर अस्माभिः इदानीं क्रियते। छात्रः एक्स्टेम्परे 5 मिनिट्स् यावत् वदेत्, तस्य रेकार्डिङ्ग् भवेत्। रेकार्डिङ्ग् कृत्वा सद्य एव अपलोड् भविष्यति परीक्षा विभागस्य वेब्सैट् मध्ये, पोर्टल् मध्ये। वीडियो दृष्ट्वा एव सः अध्यापकः अङ्कं दद्यात्। यद् अस्य क्रेडिट् इत्यस्य कृते कति अङ्काः निर्धारिताः, तेषु अङ्केषु कति अङ्कं एषः लब्धवान्। छात्राणां नाम, अध्यापकस्य नाम, वीडियो रेकार्डिङ्ग्, अङ्काः पुरतः भवन्तः सर्वेपि द्रष्टुं शक्नुवन्ति। तथा मौखिकी परीक्षा यदि एकस्मिन् सत्रे वारचतुष्टयं भवति, वारचतुष्टयं 3 मासेषु, 4 मासेषु मन्ये, प्रतिमासं यदि एकवारं मौखिकी परीक्षा भवति, तया दृष्ट्या परीक्षणं भवति, न्यूनमेव ट्रान्स्पेरेन्सी स्यादेव। तेनैव कारणेन अध्यापकानामपि छात्राणामपि उपस्थितिः, रेस्पान्सिबिलिटी च भवितुमर्हति। इति यत् चिन्तनम् अस्माकं विश्वविद्यालयस्य वर्तते, तेन चिन्तनेन इदानीं यत् राजपूत महोदयः उक्तं यद् कथं भवितुमर्हति, तत्र पङ्क्चुअलिटी संस्कृतमहाविद्यालयेषु प्रथमं स्यात्। अयं यः विधिः अस्माभिः चितः, तत्र तु मन्ये छात्राणाम्, अध्यापकानां, यद्यपि अस्माकम् अध्यापकाः रेस्पान्सिबल् सन्ति एव, छात्राः अपि सन्ति, तथापि अनिवार्यता भवति चेत् अस्माकं सौकर्यं स्यादेव। इति दृष्ट्या मौखिकपरीक्षा शास्त्रार्थस्य, नाटकस्य, इदानीं किमस्ति, यदा नाटकस्य अवसरः आयाति, कः छात्रः आगच्छेत्, केषाञ्चिदपि प्रशिक्षणं सर्वत्र न भवति, किन्तु अत्र तु अस्माभिः प्रावधानमेव विहितं कि नाटके तेषां प्रवृत्तिः भवतु, प्रश्नमञ्चेपि प्रवृत्तिः भवतु, किञ्च प्रदत्त बहिः कार्यं NSS भवति, NS कृते कुत्रचित् प्रेषयितुं वयम् इच्छामः, अहं किमर्थं गमिष्यामः, कः लाभः, तदर्थमपि अङ्कानां प्रावधानम् अस्माभिः विहितं। नाटकस्य कृतेपि, प्रश्नमञ्चस्य कृतेपि अङ्कानां प्रावधानम् अस्माभिः विहितम्। एवं प्रकारेण एषा या पद्धतिः, तस्याः तत्र अस्माभिः अस्माकं कुलपतीनाम्, अस्माकं विश्वविद्यालयस्य आचार्याणां, संकायाध्यक्षाणां, विभागाध्यक्षाणां, परिसरनिदेशकानां सर्वेषामपि यत् चिन्तनं वर्तते, तेन चिन्तनेन वयम् अग्रे गन्तुम् इच्छामः। राष्ट्रीयशिक्षानीतेः क्रमशः अस्मिन् सत्रे शास्त्री प्रथमवर्षे, आचार्य प्रथमवर्षे च इंट्रोड्यूस् कुर्मः। अग्रिमे वर्षे शास्त्री द्वितीयवर्षे, आचार्य द्वितीयवर्षे च करिष्यामः। तदग्रिमे वर्षे शास्त्री अन्तिमे वर्षे करिष्यामः। एतावता 3 वर्षैः सम्पूर्णस्य कार्यक्रमस्य क्रियान्वयनं कर्तुम् अस्माकं कुलपतयः दृढसङ्कल्पाः सन्ति। एतदर्थम् अस्यां सभायाम् अस्माकं परिसरपक्षतः, विश्वविद्यालयपक्षतः, संकायाध्यक्ष, निदेशक, सर्वेषां पक्षतः, तत्र श्रीमताम् अस्माकं कुलपतिमहोदयानां, किञ्च अत्र अद्य सर्वे कुलपतयः प्रायः 3 विश्वविद्यालयानां समागताः सन्ति। संस्कृतविश्वविद्यालयानाम् अन्येषामपि कुलपतयः, किञ्च उत्तरप्रदेश संस्कृतसंस्थानस्य अध्यक्षाः तेपि सन्ति। सर्वैः सम्भूय, परस्परं सम्भूय यदि राष्ट्रीयशिक्षानीति दृष्ट्या समन्वयपूर्वकम् अध्ययनस्य, अध्यापनस्य, परीक्षायाः सञ्चालनं कर्तुम् एकत्रीभवन्ति, मन्ये सर्वेषामपि छात्राणामपि अस्माकमपि उत्साहस्यापि वृद्धिः भवेत्, कल्याणमपि भवेत्। पुनः इतः अधिकं किमपि न उक्त्वा पुनः प्रणम्य सर्वान् विरमामि। जयतु भारतं, जयतु संस्कृतम्।